पुनर्मीलनम्। चन्द्रोदयः जातः। अद्य सागरतरङ्गाः अधिकाः तीव्राः आसन्। मन्दारः तत्र एव भ्रमन् आसीत्। तान् सागरतरङ्गान् प्रपश्य तस्य मनः शान्तं भवति स्म। विविधाः सकारात्मकाः तथा च नकारात्मकाः विचाराः तस्य शिरसि चण्डवात इव एकत्रीभवन्ति स्म। शान्ते चण्डवाते सः गृहं प्रत्यागच्छति स्म। अद्य अपि मन्दारः ततः प्रातिष्ठत्। तदा एव सागरतीरे तेन कोऽपि मनुष्यः दृष्टः। सः मनुष्यः शनैः शनैः सागरं प्रति गच्छन् आसीत्। मन्दारः सत्वरं तत्र अधावत्, तं मनुष्यम् अरुणत्। सः वयोवृद्धः मनुष्यः नयनौ निमील्य समुद्रं प्रति अचलत्। मन्दारः तम् आकर्ष्य सागरतटे अनयत्। महोदय, महोदय, विरमतु, अविचारं मा करोतु। इदं जीवनं बहु सुन्दरम्, आत्महत्यां मा करोतु। भवतः समस्याम् आवां निवारयावः। न कोऽपि मम समस्यां निवारयितुं शक्नोति। अधुना इयम् एकाकिनता मत्कृते असह्या। नरकतुल्यात् जीवनात् मरणं वरम्। महोदय, निराशं मा भवतु, परमेश्वरे विश्वसतु, समस्यानिवारणं निश्चयेन भविष्यति। इति उक्त्वा मन्दारः तं स्वस्य गृहम् आनयत्। दापोलीग्रामे सागरतीरात् अदूरम् एकस्मिन् सदने सः निवसति स्म। सदनस्य उभयतः नारिकेलवृक्षाः आसन्। सदने तौ आगतवन्तौ। सर्वे कुटुम्बिनः निद्रिस्ताः। ते सर्वे मन्दारस्य दिनचर्यां जानन्ति स्म। अतः तस्य प्रतीक्षाम् अकृत्वा सर्वे शेरते स्म। मन्दारः तं महोदयम् अतिथिप्रकोष्ठे आनयत्। सः वयोवृद्धः मनुष्यः साश्रु अतिष्ठत्। किञ्चित् जलं पीत्वा सः शान्तः भूतः। मन्दारः अवदत्, अत्र भवान् शान्ततया स्वपितु। श्वः संवदावः। शान्तनिद्रा निर्गता मम जीवनात्। अयम् अन्धकारः मां दग्धयति। एवं मा वदतु। यदि भवान् न कुप्यति चेत् किञ्चित् पृच्छामि वा? आम्, पृच्छतु। किं कारणमस्ति आत्महत्यायाः? एतादृशः भयङ्करः विचारः किमर्थम् उत्पन्नः? किं कारणम्? संयमस्य परिसीमा, इदमेव कारणम्। अधुना सीदामि अहम्। क्षणद्वयपर्यन्तं सः मनुष्यः नयनौ निमील्य उपविष्टः। तदनन्तरम् अवदत्, मम नाम घनश्यामदेसाई इति। यौवने अहं निसर्गप्रेमी आसम्। पर्यटनं, वनभोजनं, गिर्यारोहणं मह्यम् अतीव रोचते स्म। मम कुटुम्बिनः तु अस्मात् कारणात् मयि असन्तुष्टाः आसन्। मम सामाजिकं तथा कौटुम्बिकजीवनं समाप्तम् एव। कौटुम्बिकं दायित्वं पूरीकर्तुम् अहम् असमर्थः। अतः एकदा कलहः जातः। तदा अहं गृहं त्यक्त्वा अन्यत्र आगतवान्। तदा अरण्यम् एव मम सर्वस्वं भूतम्। तत्र पक्षिनिरीक्षणं, वृक्षनिरीक्षणं करोमि स्म। अरण्ये सन्तुष्यामि स्म। मया तु व्याघ्रद्वन्द्वं, नकुलसर्पयोः द्वन्द्वयुद्धम् अपि दृष्टम्। सिंहेन कृता मृगया अपि दृष्टा मया। प्रतिदिनं शीतले जलप्रपाते स्नामि स्म। आदिवसम् अटित्वा रात्रौ झटिति निद्रामि स्म। एकदा तस्मिन् अरण्ये मत्पुरतः एकः गजः आगतः। यद्यपि पालनयोग्यः अयं पशुः, तथापि तस्य मूलस्थानं तु अरण्यमेव। सः अजस्रगजः माम् अभ्यधावत्। स्वस्य शुण्डया अताडयत्। मम शरीरं प्रहारविद्धं जातम्। किन्तु तथापि मम निसर्गप्रेम तु नैव न्यूनीभूतम्।
केवलम् अस्मात् प्रसङ्गात् अनन्तरं मम अटनं तु न्यूनीभूतम्। अपरं नगरम् आगत्य सामान्यजीवनम् आरब्धं मया। इदानीं प्रहारपीडा अपि शून्यीभूता। अरण्यस्मृतिभिः सह नूतना दिनचर्या आरब्धा। किन्तु अधुना मम जीवनम् एकाकिनम् आसीत्। केवलं कार्यालयिनः सहकारिणः मम एकाकिनतां न्यूनीकुर्वन्ति स्म। तन्मध्ये एकः वयोवृद्धः सहकारी आसीत्। तस्य नाम श्री दिनकरमहोदयः। दिनकरमहोदयः सदैव चिन्ताकुलः अस्ति स्म। तस्याः पौत्री अलका बहु शोभना आसीत्। अलकायाः पितरौ तु पूर्वमेव दिवङ्गतौ। दिनकरमहोदयः अलकायाः उत्तरदायित्वं स्वीकर्तुं मां प्रार्थयते स्म। वर्षद्वयोत्तरं दिनकरमहोदयः दिवङ्गतः। अहमपि वचनानुसारम् अलकायाः उत्तरदायित्वं स्वीकृतवान्। मम एकाकिनता तु अधुना समाप्ता। जीवनस्य तृतीयं पर्व मम कन्यया सह सुखेनैव आरब्धम्। अलकायाः कृते मया अखिलं सदनं सुशोभितं। तस्यै पुष्पाणि अरोचन्त। अतः अहम् अग्राङ्गणे विविधाः पुष्पवल्लीः आरोपितवान्। सा सुस्वभावा, लीलानिपुणा, रसिका च आसीत्। सा यावती यौवने प्रविष्टवती तावती सुन्दरा अभवत्। शनैः शनैः सा गृहकृत्यदक्षा अभवत्। स्वस्य पाककलया सा जनान् तोषयति स्म। अधुना सा विवाहयोग्या भूता। अतः मया वरसंशोधनम् आरब्धम्। किन्तु सा तद्विषये उदासीना आसीत्। एकदा अहं कार्यालयात् प्रत्यागतवान्। तदा सा दोलायाम् उपविष्टवती। सा इयती विचारमग्ना आसीत् यत् मम आगमनम् अपि तया न अवगतम्। अलके, किम् अभवत्? अद्य महाविद्यालयात् अचिरम् आगतवती? अहं पृष्टवान्। तात, भवान् मत्कृते वरसंशोधनं करोति किल? आम्, अधुना त्वं विवाहयोग्या असि। महाविद्यालये कोऽपि अस्ति वा या मम रूपाढ्यां कन्यायाम् अनुरक्तः अस्ति? न हि तात, अहं तु ब्रूहि वत्से, यत् ते मनसि अस्ति तत् सर्वं ब्रूहि। तव मनश्शान्ति मत्कृते महत्त्वपूर्णा। तात, माता कुत्र अस्ति? सा मां स्मरति वा? युवयोः कलहः जातः वा? उत अन्यत् कारणं? किम् अभवत्? कृपया साद्यन्तं कथय। तव प्रश्नानाम् उत्तराणि श्वः दास्यामि। इदानीं किञ्चित् खादित्वा निद्रावः। भवत्कृते मम मनश्शान्तिः महत्त्वपूर्णा वा? अत एव मम प्रश्नानां निरसनं करोतु, न चेत् मम निद्रानाशः भवति। अलके, मयि विश्वस। अहं श्वः निश्चयेन कथयामि। अहं निरुत्तरः। अहं स्वस्य प्रकोष्ठम् आगतवान्। तस्यां रात्रौ अहम् एकं पत्रं लिखितवान्। यस्मिन् पत्रे मम भूतकालः, अलकायाः भूतकालः, आवयोः मीलनम्, एते सर्वे घटकाः उल्लिखिताः आसन्। अन्यद्युः उषःकाले एव सा अन्ते आगतवती। सा बहु अधीरा आसीत्। किन्तु अहं ताम् उक्तवान् यत् एकं पत्रं प्रपठ्य तस्याः प्रश्ननिरसनं भविष्यति। तदनन्तरं किमपि अनुक्त्वा अहं कार्यालयं प्रस्थितवान्। अद्य मम मानसिका अवस्था भयङ्करा आसीत्। अलकायाः प्रतिक्रियाविषये उत्सुकः आसम् अहम्। प्रदोषकाले अहं प्रत्यागतवान्। सर्वत्र शान्तता आसीत्। अखिलं गृहं रिक्तम् आसीत्। अलका तु नासीत् एव। अहं तां शतवारम् आहूतवान्, किन्तु मम प्रकोष्ठे एकस्याम् उत्पीठिकायाम् अपरं पत्रम् आसीत्। तत् पत्रं मया पठितम्। अलका मां धन्यवादान् दत्तवती। पितामहस्य मरणोत्तरं तस्याः दायित्वं स्वीकृत्य अहं ताम् उपकृतवान्। किन्तु इदानीम् अयम् उपकारस्य भारः क्लेशकारकः। अत एव सा मां मम गृहात्, मम जीवनात् निर्गतवती। अहं वारं वारं ताम् आहूतवान्। मम निरपेक्षं प्रेम तस्याः कृते क्लेशकारकं भूतम्। अहम् उच्चैः आक्रोशितवान्। अलके, अयि अलके, कुत्र असि त्वम्? अलके, अलके।
देसाई महोदयः अरोदत्। मन्दारः अपि साश्रुनयनं शृण्वान् आसीत्। ततः पुनः एकाकिनः भूतः अहम्। अधुना सीदामि। अलकया विना इदं जीवनं व्यर्थम्। मन्दारः अवाक् आसीत्। केवलं सः प्रार्थयत्, पितापुत्रेभ्यां मेलनं पुनः भवेत्। 10-15 निमिषाः शान्ततापूर्णाः। मन्दारः जागृतः अस्ति इति सन्दृश्य तस्याः भार्या प्रकोष्ठे आगतवती। तस्मिन् प्रकोष्ठे शीतलः चन्द्रप्रकाशः आसीत्। मन्दारः तस्याः परिचयं दातुं किञ्चित् उक्तवान्, किन्तु तदा एव केचन रोदनपूर्णान् शब्दान् श्रुतवान्। अलके, अयि अलके, अलके, अलके।